तो दृश्ये किलता शरणामक्षता स्थानिता जुम्बिता कंपिता दिक्तता हा सुषमा या भवदंगतुलांगता हा प्रजापदो परि वारिदरा अस्तव्या विपुलकर तो यदारानी दिशि दिशि पशुपाना मण्डले दण्ड्यमाने कुपितहरिकृतातन्नः पाहि पाहिति तेषां वचनम् अजित शृण्वन् मा विभीत भी इत्यभाणिः कुलैह खलु गोत्रो दैवतं गोत्रशत्रो वीतमिह सर्युन्द्यात् को नु वः संशयोऽस्मिन् इति सहसितवादी, देव त्वरितम् उदमं मूलो मूलतो बालदोर्भ्यां तदनुगिरिवरस्य प्रोद्धृतस्यास्य तावत् सिकतिलमृदुदेशे दूरतो वारितापे परिकरपरिमिश्रान् धेनुगोपानदस् त् उपनिददत् अदत्ता हस्तपद्मेन शैलम् भवति विध्रुतशैले बालिकाभिः वयस्यैः अपि विहितविलासं के लिलापादिलोले सविधमिलितधेनु एकहस्तेन कण्डूयति सति पशुपालाः सर्वे अतिमहान् गिरिशतु वामके करसरोरुहितं धरते चिरं किमिदमद्भुतमद्रिबलं न्विती त्वदवलोकिभिखति गोपकैः अहदाष्टममुष्य वटोर्गिरिं यतितभारसावव रोपयेत इति हरिस्त्वयि बद्धविगर्हणो दिवससप्तकमुक्रम वर्शयत् अचलति त्वयि देवपदात्पदम् गलित सर्वजले च गणोत्करे अपहृते मरुतामरुतां पतिः त्वदभिशङ्कितधीः समुपाद्रवत् शममुपेयुषि वर्षभरे तदा पशुपधेऽनुकूले च विनिर्गते भुवि विभो समुपाहितभूधरः प्रमुदितैः पशुपैः परिरेबिषे धरणिमेव पुरादृतवानसि क्षितिधरोद्धरणे तव कश्रमः इति नुतः त्रिदशैः कमलापते गुरुपुरालय पालय मां ददात् नारायण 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 ನಾರಾಯಣ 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 ಶ್ರೀಕೃಷ್ಣಾರ್ಪಣಮಸ್ತು